प्रीतिसुनिष्ठिरं मार्कण्डेय उवाच ततस्तौ सहित विप्रतं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ सुज पार्थिवसत्तमः कृत्वा तौ यथान्यायं यथार्हं तेन संविदम् उपविष्टौ तथा काश्चित् चक्रोतरवेश पार्थिवौ राजोवाच भगवंस्त्वामहं पृष्टोमिच्छामेकं वदसुतात् दुःखाय यन्मे मनसः स्वचित्ताय मम तं गतराज्यस्य राज्यङ्गस्य खिलसुपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च अनुकृतः पुत्रे दारिद्र्यस्थितोजितः स्वजनहित्यक्ष ते सुहार्दिताप्यते एवमेष तदाहं च द्वावप्यन्त्यन्त दुःखितौ दृष्टदोषेऽपि विषये मोत्वागक्षमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानोरपि ममस्य च भवत्येषा विवेकान्तस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषये गोचरे विषयस्य महाभागयाति चैवं पृथक् पृथक् दिवान्धः प्राणः केचिद्रात्रावन्धः सापरे केचित् दिवाधारात् प्राणस्तुल्यदृष्ट्यः ज्ञानिनां सत्यं किं तु तेन केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां चेत्तेषां तुल्यमन्यद्वयोः ज्ञाने पिषति पश्यतान् पतङ्गाचनं सञ्जुषो कणमोक्षान्मोहात् पीड्यमानानपि क्षुधा मानुषमर्जव्याघ्रः साभिलाषः तन्तते लोभात् प्रत्युपकाराय न निवेदान् किं न पश्यसि तथापि मोदावर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पदेः महामाया रैशिष्यातया सम्मूयते जगत् ज्ञानिनां विजेतांशी देवी भगवती सा बलादाकृष्य मोहाय महामाया प्रयच्छते तया विशुद्धे विश्वं जगते तच्चराचरं सैषा प्रसन्नावदानं भवति मुक्ते सा विद्या ब्रह्मा मुक्तिर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन्कायि सा देवी महामायेति अम्बवान् ब्रवीति कथमुत्पन्ना सा कर्मास्य किं द्विज यत्प्रभावः सा देवी यस्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि तत्तो ब्रह्मविदम्बर ऋषिरुवाच नित्येव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्निता लोकेशा नित्यप्यविद्यते योगनिद्रामिदा विष्णुर्जगत्ये कारणविकृते आस्तीर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः तद्वादावसरो गौरवविख्यातो मधुकेटवौ विष्णुकर्णः मलद्भूतौ हन्तुं ब्रह्माणमुद्यतौ स नाभिकमले विष्णुतो ब्रह्मा प्रजापतेः दृष्ट्वा तावसरौ चोग्रं सुप्तं च जनार्दनं तुष्टावयोगनिद्रां तामेकाग्रहृदयस्थितः विबोधनार्थाय हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं तेजसंहारकारिणीं निद्रां भगवतीं विष्णुर्तुलां दिशः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं सदा त्वं हि वसत्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रास्था नित्या यानुच्चार्य विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयि तद्धारिते विश्वं तैतत्सृज्यते जगत् त्वयि तत्पाल्यते देवी त्वमस्यन्ति सर्वदा दृष्टौ सृष्टिरूपा त्वं धीरूपा जपालने तदा संहृति रूपान्ते जगतस्य जगन्मे महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभागिनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरीस्त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टितुधातुष्टित्वं शान्तिक्षान्तिरेव च खड्गिनी सूलिनी घोरागदिनी जक्नी तथा शङ्किनी चापि निबाणावसुन्नी परिगायुधा सौम्या सौम्यतराशेष सौम्येभ्य सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाक्लात्मिके तस्य सर्वस्य या शक्तिः सत्त्वं किन्तु यद्दा या क्रिया जगत्स्रष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावशं नीतः तस्त्वं सोऽतु महेश्वरः विष्णुः शरीरग्रहणमहमीशानेव च कालिदासे तोहतस्त्वं स्तोतुं शक्तिमान् भवेत् सात्त्वमित्थं प्रभावेश्वरदारिर्देवी संसुधा मोहितौ द्वादशावसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामचितो लघु बोधस्य कृतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं तदा देवी तामसी तत्र वेदसा विष्णोः प्रबोधनार्थाय निहन्तु मधुकैटभौ नेत्रास्य नासिका बाहुरदेभ्यस्तथो रसः निर्गम्य दर्शनेतस्थौ ब्रह्मणो व्यक्तधर्मणः उत्तस्थौ च जगन्नाथस्तया मुक्तोर्जनार्दनः एकार्णवेहिषेण ततः सद्दशेतौ मधुकैटभौदात्मानावति विद्यप्राक्रमौ क्रोधरक्तक्षणावत्तं ब्रह्माणं जनितोद्यमौ समुत्थाय तस्थाभ्यं हृदे भगवानरीः पञ्चवर्षसहस्राणि बाहुप्रणो विभोः तावप्यतिबलोन्मत्तो महामाय विमोहितौ उक्तबन्धौ रस्मत्तो व्रीतामिति केशवम् श्रीभगवान् उवाच भवेतामद्य तुष्टो मोद्योगभावपि किमन्येन वर्णात्र एतावद्धियुक्तं मम ऋषिरुवाच वञ्चिताभ्यां निददा सर्वमापोमयं जगत् विलोकिताभ्यां ददिदो भगवान् कमलेक्षणः आवां जहिन यत्रोर्विसलिलेन परिप्लुता ऋषिरुवाच तदित्युक्त्वा भगवता शङ्खचक्रगदाब्धा कृत्वा जगणे वैच्छिन्ये जगणेशरशीतयोः एवमेषा समुत्पन्ना ब्रह्मणा सुता स्वयं प्रभावमस्या देव्यास्तु भूयश्च वदान्ते ओम जय जय श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवीमात्महे प्रथम ओम तत्सत् श्री जगदम्बार्पणमस्तु तो पूर्णामनोरथा यजमानस्य कामाः अम्बे मात की जय।